ओम पुंडरीकाक्ष पुनातो ओम पुंडरीकाक्ष पुनातो ओम पुंडरीकाक्ष पुनातो त्रिराचम्या ओम केशवाय नमः ओम नारायणाय नमः ओम माधवाय नमः हस्तो वृक्षाय गोविंदाय नमो नमः यजमानस्य स्वस्तितिलकधारणम् ओम मा स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः ओखा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टाने मेहे स्वस्ति नो बृहस्पतिर्दधातु द्यौः शान्तिरन्तरिक्षगों शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि यतो यतः समीहसे ततो नो अभयम् कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुशान्तिर्भवतु श्रीमन्महागणाधिपतये नमः लक्ष्मीनारायणाभ्यां नमः उमामहेश्वराभ्यां नमः वारीहिरण्यगर्भाभ्यां नमः सतीपुरन्दराभ्यां नमः दातापितृचरणकमलेभ्यो नमः इष्टदेवताभ्यो नमः कुलदेव